प्रियदर्शकाः नमस्कारः। अद्य अस्मत् समक्षं कश्चन विशिष्टः शास्त्रधुरन्धरः अस्ति, यः शास्त्रे अपि प्रवीणः अथ नाम प्रयोगे अपि तथैव प्रवीणः, भाषाक्षेत्रे अपि असौ महान्तं श्रमं विहितवान्। तत्र कुप्पा बिल्वेश शर्मा महोदयः। महोदय, अत्र भवतः स्वागतं वार्तावल्याः साक्षात्कारसरण्यां। नमो नमः। मम प्रथमः प्रश्नः यत् वस्तुतः काशीनगरे भवान् साम्प्रतं सम्पूर्णानन्दसंस्कृतविश्वविद्यालये तत्र पाठयन् अस्ति। ज्ञातुकामः अहं यत् तत्र पौरस्त्य पाश्चात्य दाक्षिणात्योदीच्यानां वस्तुतः अत्र संहतिः विदुषां कथमिव एषा संहतिः वा? सर्वेभ्यो नमो नमः। भवदीयप्रश्नस्य द्विधा समाधानं वक्तुं शक्यते। संहतिः इति नानाराष्ट्रेभ्यः आगतानां पण्डितानां समूहस्तु अत्र दरीदृश्यते। तैरेव अधिका विद्याव्याप्तिः सम्पादिता। उदाहरणार्थम् अस्माकं गुरुचरणाः एव मणिद्राविडशास्त्रिणः इति। तेषां ये गुरवः ते अत्र व्याकरणमधीतवन्तः। ते होसमने शास्त्रिणः इति। ते गोकर्णक्षेत्रादागताः, कर्णाटकक्षेत्रादागताः। तैः वेदान्तशास्त्रम् अत्रैव अधीतं। सुब्रह्मण्यशास्त्रिणः इति वेदान्तगुरु अस्माकं मणिद्राविडशास्त्रिणः वेदान्तगुरवः, वेदान्तगुरूणामपि वेदान्तगुरवः सुब्रह्मण्यशास्त्रिणः। ते तमिळ्नाडुदेशादागताः। ये व्याकरणं पाठितवन्तः ते कर्णाटकदेशात्, ये वेदान्तम् अध्यापितवन्तः ते तमिळ्नाडुदेशात्। महाराष्ट्रदेशादपि स्वयं एते महाराष्ट्रदेशादागताः पठनार्थं। तेषां परम्परा या दृश्यते, स्वयं एते अर्धं तमिळ्नाडुदेशीयाः अर्धं महाराष्ट्रदेशीयाः इत्यपि श्रूयते। अतः इयं भूमिः या वर्तते वस्तुतः विद्याभूमिः। अत्र पठने यस्य कस्यापि अत्र आगत्य पठने तत्र 10 गुणं फलितं भवति च तत्र 20 गुणं फलं भवति इति भाति। अतः सम्पूर्णाः विद्वांसः अत्रैव आगत्य पठने रुचिं कुर्वन्ति स्म। किञ्च एवमपि नास्ति, अत्र अनेके तमिळ्नाडुक्षेत्रे, आन्ध्रक्षेत्रे विशेषतः अत्र काशीनाथपण्डिताः इति एके आसन्। तेषां निकटे अध्ययनार्थं बहवः आगच्छन्ति स्म। तेषाम् इदं वैशिष्ट्यं कथ्यते। काशीनाथाः अनेकान् दाक्षिणात्यान् पाठितवन्तः। तैः निर्बन्धोऽपि कृतः, भवद्भिः स्वदेशं गत्वा विद्याव्याप्तिः कर्तव्या इति। आन्ध्रदेशे बासरक्षेत्रमित्यस्ति। तत्र व्यासः इति तस्य विकृतिः बासरा इति। तस्य व्यासः इति नाम कथम् आगतम् इत्युक्तौ ते चरित्रमेवं वदन्ति। तत्रत्य व्यासमुनिना इतः पण्डितान् नीत्वा 400 कुटुम्बान्, केवलं व्यक्तिः न, कुटुम्बान् नीत्वा सर्वेषां कुटुम्बानां व्यवस्थां च कृत्वा अत्र भवता इदं सम्पादने किं विद्यापरम्परा वर्धनीया, तत्र देशे विद्यापरम्परा नास्ति इति इतः शुक्लयजुर्वेदिनः शास्त्रविदः नीताः। तत्र व्याप्तिः प्रसारिता। कथं बुद्धिमन्तः ते, काश्यां विद्वत्परम्परा या मध्ये पूर्वं श्रूयमाणा आसीत्, या लुप्यमाना आसीत्, लुप्यमानां तां विद्वत्परम्परां संवर्धयितुं तत्रत्यैः महद्भिः महान्तः विद्वांसः अत्र प्रेषिताः। ते इदानीं या व्यवस्था 500 वत्सरेभ्यः वा 1,000 वत्सरेभ्यः तु अत्र अनेकेषां राष्ट्राणां संहतिरेव अत्र अनुभूयते। अस्तु महोदय, अत्र भवान् तु नाम दक्षिणप्रदेशवर्ती अपि, तावत् काश्यामपि तत्र सेवमानः, नाम संस्कृतं सेवमानः। ज्ञातुकामः अहं यत् साम्प्रतं जनाः विवदन्ते यत् संस्कृतं प्राचीनं, तमिळ्भाषा प्राचीना इति। तद्विषयम् अहं त्यजामि, परन्तु ज्ञातुकामः यत् संस्कृततमिळ्भाषयोः के शब्दाः सन्ति ये परस्परं तत्र नैर्भर्यम् आवहन्ति इति। सोदाहरणं कृपया। ते किं चुबुकादिशब्दाः ततः निष्पन्नाः इति, एवं ग्रामादिशब्दाः इत्यादयः शब्दाः ततः निष्पन्नाः इति वदन्ति। परन्तु वयं संस्कृतज्ञैः तत् स्वीकर्तुं शक्यते वा न वा इत्यत्र अहं तूष्णीं भवामि। कुतः स्वयमेव तत्र ये शब्दाः तैः, परन्तु अयं विशेषः अस्ति। तमिळ् तोलकापीयर् इति तस्य तोलिकापीयर् इति ग्रन्थकर्तुः नाम। अगस्त्यमुनिना प्रेरिताः अस्माकं यथा व्याकरणसम्प्रदाये
भगवता महेश्वरेण प्रेरितः पतञ्जलि पाणिनिमहर्षिः व्याकरणं निर्ममे तद्वत् अगस्त्यमुनिना प्रेरिताः एते शिष्याः परन्तु तस्मिन् व्याकरणे एकं वैलक्षण्यम् अनुभूयते तद्वशात् एते इदम् एवं भवितुमर्हति यया शैल्या पाणिनीयव्याकरणं वा इतरव्याकरणम् अनुभूयते तया शैल्या तद्व्याकरणं नास्ति उदाहरणार्थं स्पष्टार्थम् एकं वदामि आन्ध्रव्याकरणम् अस्ति संस्कृतव्याकरणञ्च अस्ति संस्कृतव्याकरणे सूत्रकारः वार्तिककारः भाष्यकारः इति यथा आन्ध्रव्याकरणेपि एकः सूत्रकारः एकः वार्तिककारः एकः भाष्यकारः भाष्यस्य अहोबिलीयम् इति किञ्चित् वदन्ति शब्दचिन्तामणिः इति नाम्ना किञ्चित् तत्रापि एवं विशेषः आन्ध्रव्याकरणं वा इतर बहूनि व्याकरणानि संस्कृते एव लिखितानि अस्तु परन्तु भाषा तु प्रादेशिकी सूत्राणि प्रायः संस्कृते एव सन्ति संस्कृत यदि स्वकीयभाषायां लिखन्ति चेदपि संस्कृतबाहुल्यं तमिळ्भाषायां तु तन्नास्ति यद् व्याकरणं लिखितं सम्पूर्णं स्वकीयैरेव शब्दैः निर्मितं तद्विशेषः तत्र अवश्यम् अनुभोक्तुं शक्यते तद्दृष्ट्वा संस्कृतस्य प्रभावो नास्ति इति बहवः चिन्तयन्ति यथा मण्डपशब्दः अस्ति कदाचित् मन्ये क्वचित् अधीतवान् यत् मण्डपशब्दः तमिळ्भाषा सम्पृक्तः एव परन्तु यथा साम्प्रतं मडिधातोः प्रकल्पनम् अस्माभिः कृतम् अथ तत्र मण्डान् पाति पिबति वा एवं किमपि अस्ति तर्हि एवं भूतान् शब्दान् कथमिव तत्र भावयति भवान् यत् वस्तुतः संस्कृतशब्दः असौ अथवा मूलतः तमिळ्भाषायाः एव अत्र मुक्तं खलु तस्मिन् व्याकरणे अत्यन्तं वैशिष्ट्यमस्ति इतरेषां प्रभावम् अनपेक्ष्यैव तद्व्याकरणं रचितं परन्तु तस्मिन् ग्रन्थे तस्य ग्रन्थुः स्तुत्यर्थम् इदमुच्यते मया ऐन्द्रव्याकरणेन प्रचोदितः इदं लिखामि इति ग्रन्थकारः वदति स्वयं तमिळ्भाषायां यः व्याकरणं तलिकाव्यम् इति यदुच्यते कापियं तस्मिन् एवं ग्रन्थकर्तुः स्तुतिपरेषु तमिळ्भाषायामेव ते श्लोकाः सन्ति तेषु श्लोकेषु इदम् अनुभूयते चान्द्रव्याकरणात् प्रचोदितः ऐन्द्रव्याकरणात् प्रचोदितः इति इत्युक्ते नाम संस्कृतस्य कथमपि तत्र विवादास्पदत्वं नाम भजेत परन्तु अनेन ज्ञायते मण्डपादिशब्दाः प्रसिद्धाः अस्माकं तु प्रसिद्धः किञ्च व्याकरणम् इत्यस्य सीमा अस्माभिः ज्ञातव्या इति अहं चिन्तयामि व्याकरणस्य सीमा तु तावदेव भाषा तु लोकाधीना भाषा व्यवहारतः ज्ञायते व्यवहृतायां भाषायां गुणदोषविचारः व्याकरणेन क्रियते इति कृत्वा व्याकरणात् प्राग् भाषा नास्ति इति अस्माभिः कल्पयितुं न शक्यते तत् प्रागपि यथा तत्र तेषां मुख्यः हेतुः स्यात् परम्परा अनादिः इति यथा वेदपरम्परापि अनादिरेव अस्ति इति कृत्वा उभयोः समकक्ष्यत्वम् अहं वदामि इदं प्राचीनम् इदं पुरातनम् इति विवादो मास्तु उभयोः समकक्ष्यत्वमेव अस्तु संस्कृतमपि इदानीं यथा अत्र भवतां जातेः पुरातनत्वं लभ्यते वैदिकवाङ्मयस्यापि पुरातनत्वं लभ्यते इति कृत्वा तत्र शब्दास्तु संस्कृतशब्दाः इत्येव अवश्यं स्वीकर्तव्याः इति अतः अहं मन्ये संस्कृतभाषाप्रभावः यः अस्ति तं प्रभावं न्यूनीकृत्य यः कश्चित् यत्किञ्चित् प्रादेशिकभाषासु व्याकरणं रचितं तत् तमिळ्भाषायामेव कुत्रापि भाषायां नोपलभ्यते इति तमिळ्भाषाव्याकरणे अत्यन्तम् इदं सौन्दर्यं तत् स्वीकृत्यैव अतः इदं वक्तुं शक्यते इति चिन्तयामि तदीय प्रामाणिकव्याख्यातृभिः कैः इदं नोक्तं संस्कृतम् इदं व्याकरणं संस्कृतापेक्षया प्राचीनमिति अनन्तरं प्रायः आधुनिकैः कैश्चित् भाषाविज्ञैः एतादृशी चर्चा नीता पूर्वं या पारम्परिक व्याख्यासरणिः या वर्तते तमिळ्भाषाव्याकरणस्य तस्य व्याख्यानेषु कुत्रापि इदं नोपलभ्यते अपि तु अनुकूलमेव लभ्यते पाणिनीयशिक्षातः एते अंशाः स्वीकृताः ऋग्वेदतः एते अंशाः स्वीकृताः इति अनेकानि स्थलानि उपलभ्यन्ते ते एव बहुषु स्थलेषु एतादृशविषये चर्चा ग्रन्थकर्तुः नामेव उन्नोल्लिख्यते तत्र एवम् अहं चिन्तयामि प्राचीनैः अस्मिन् अंशे विवादः न कृतः तत्र किं सौन्दर्यमस्ति इत्येव दृष्टवन्तः
तमिळ्भाषा वा भवतु, आन्ध्रभाषा वा भवतु, संस्कृतभाषा वा भवतु। बहुशः धन्यवादः अत्र भवता विशिष्य नाम अनेकानि तथ्यानि उद्घाटितानि नाम अस्मदीयाः ये दर्शकाः सन्ति तेपि प्रतिकृत्याः अनुभवेयुः। अहं पुनरपि अत्र भवते धन्यवादान् समर्पयामि। नमो नमः। नमो नमः। ज्ञान